ओम प्रतिष्ठित प्राण उत्पल प्राप्ति सर्वाणि शांति सर्वमंगल कामना निश्चित कार्य सिद्ध्यर्थं वा श्री भगवत प्रीत्यर्थं वा भगवते रामचन्द्राय कृपा प्राप्ति फल प्राप्ति एतत् तत्ते यथा विमुक्त्यनुसारेण मणिवारस्ति आश्विनः श्वेताः सेताक्षोरुचे रुद्राय पशुपतये कारणाश्यामा अवृप्तान् रौद्रान् भो रूपाः। स्नानयान्ते पयः स्नानम् ॐ पयः पृथिव्यां पय ओखधीखो पयोऽन्तरिक्षे पयोधाः पयस्पतिः प्रदिशः शन्तो मह्यं भगवते शां सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। पयः स्नानान् समर्पयामि। पयः स्नानयान्ते शुद्धोदकेन स्नानीयं जलं समर्पयामि। शुद्धोदक जल स्नानयान्ते तदि स्नानं मादधिक्राभ्रो अकारिखं विष्णोरसस्वाजिनः शूर्भेनो मुखाकृतप्राण आयुगुङ्गितारिखत नर्मदेश्वराय शां सदाशिवेभ्यो नमो नमः। दधि स्नानान् समर्पयामि। दधि स्नानयान्ते शुद्धोदकेन जले स्नानम्। स्नानयान्ते शुद्धोदकेन जले स्नानं समर्पयामि। शुद्धोदक जले स्नानयान्ते घृतेन स्नानम्। ॐ घृतमिमिक्षे घृतमचयो घृते श्रितो घृतमश्वधामनुश्वधम माधयस्य स्वाहा। घृतं वृषभवक्ष्यहव्यं रसानाम् उत्तमं त्वाज्यां देवानां च सदा प्रियां तेन त्वं स्थापितो देव मम कान्तिप्रदो भव। श्रीशां सदाशिवेभ्यो नमो नमः। घृतेन स्नानान् समर्पयामि। घृतेन स्नानयान्ते शुद्धोदकेन जले स्नानान् समर्पयामि। शुद्धोदक जले स्नानयान्ते मधुस्नानं मा मधुपादारितायते मधुक्षरन्दिषन्धवः मार्भिर्णः छन्दोगधि मधुनतोघशो मधुत्वार्थिवग्रजः मधुद्यौर्स्तुनापिता मधुमाननो अस्तु मां मधुसूर्या मार्भिर्गावो भवन्तु नः। मधुस्नानान् समर्पयामि। मधुस्नानयान्ते भगवते शां सदाशिवेभ्यो शुद्धोदकेन जले स्नानान् समर्पयामि। शुद्धोदक जले स्नानयान्ते शर्करा स्नानं। ॐ तान् सर्कारा भवञ्च सर्काराणां सर्कारातं वज्रोडै सर्कारा वसुरग्नीय सर्कारामिरग्नि परिमृणोति वज्रोडैवाशुं परिदयातिः। श्यां सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। शर्कराय स्नानान् समर्पयामि। शर्कराय स्नानयान्ते शुद्धोदकेन स्नानान् समर्पयामि। शुद्धोदकजलस्नानयान्ते पञ्चामृतं स्नानं पञ्चनद्यः सरस्वतीर्मपेयन्ते स्तोत्रसः सरस्वतीर्तु पञ्चधासो देशय भवत्सरित पञ्चामृतेन स्नानान् समर्पयामि। पयोदधिघृतं चैव मधुरास्तर्करान्वितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृहीतां भगवतेषां सदाशिवेभ्यो नन्देश्वराय महादेवेभ्यो नमो नमः। पञ्चामृतेन स्नानां समर्पयामि। पञ्चामृतस्नानयान्ते शुद्धोदकेन स्नानान् समर्पयामि। शुद्धोदकजलस्नानयान्ते गन्धोदकेन स्नानं। ओम गन्धद्वारां द्वादशाणितपुष्टाङ्गश्रेणीश्वरभूतानां तामिहोपहवे श्रियं श्रीशां सदाशिवेभ्यो नमो नमः। गन्धोदकेन स्नानान् समर्पयामि। गन्धोदकस्नानयान्ते शुद्धोदकेन जले स्नानान् समर्पयामि। शुद्धोदकजलस्नानयान्ते सुगन्धिद्रव्यैकरणस्नानं। त्र्यम्बकं यजामहे सुगन्धें पुष्टिवर्धनं मा ऊर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात्। भगवते शां सदाशिवेभ्यो नमो नमः। सुगन्धिजलैः स्नानान् समर्पयामि। गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमदन्तमदापहारं वाराणसीं पुरपतिं भज विश्वनाथं। गङ्गे च यमुने चैव गोदावरी सरस्वतीर्नर्मदे सिन्धु कावेरी जलस्मिन् सन्निधिं कुरु। श्रीशां सदाशिवेभ्यो नमो नमः। गङ्गाजले स्नानान् समर्पयामि। विजयपत्राणि स्नानं। ॐ विजन्धनुः गवृदिनो विशल्यो बाणवा उत अनिषण्यसजा इखव आभूषणिखङ्गदेः। भगवतेषां सदाशिवेभ्यो नमो नमः। विचित्राणि स्नानीयं जलं समर्पयामि। वस्तोदुवस्त्रं समर्पणम्। असौजो वसर्पतिरीलगृह्वो विलोहितः उतैनं गोपा अदृशन्नजिसन् सदिष्टो मृत्यार्तिनः। भगवतेषां सदाशिवेभ्यो नमो नमः। वस्तोदुवस्त्रेण समर्पयामि। वस्त्रान्ते यज्ञोपवीतं यज्ञोपवीतं परमं पवित्रं प्रजापतिर्या सहजं पुरस्तात् आयोंशमुग्रां प्रतिमोञ्च शुभ्रां यज्ञोपवीतं बलमस्तु तेज। नर्मदेश्वराय भगवतेषां सदाशिवेभ्यो नमो नमः। वस्तोदुपवस्त्रं समर्पयामि। आचमनीयं जलं समर्पयामि। यज्ञोपवीतं समर्पयामि। भस्मानुलेपनं नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च श्यां सदाशिवेभ्यो नमो नमः। भस्मानुलेपनं मातृपण्डादित्रिकं समर्पयामि। श्वेतक्षत् समर्पयामि। अक्षन्नमीमदन्तः प्रियाय धूखतः हस्तघ्नो नमिष्ठयामतियोषान् भिद्रते हरिः। भगवतेषां सदाशिवेभ्यो नमो नमः। अक्षतं समर्पयामि। बिलपत्राणिं समर्पयामि। नमो बिल्बिने च कवचिने च नमो पर्विणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्धुव्याय च हनन्याय च श्रीशां सदाशिवेभ्यो नमो नमः। बिलपत्राणिं समर्पयामि। अथन्यासं ॐ मनोजूत्रचुखतामाजस बृहस्पतिर्जन्ममीमान्तनोत्वरिष्ठं जनगुंशमिमं दधातु विश्वे देवास इह मादयन्ताम्। ॐ प्रतिष्ठं हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुकाशं माजभप्रवयामुजिहानः प्रभानवः शुषितेनाकमच्छ शीर्षे स्वाहा मूर्धानन्दिवो अलतिं पृथिव्या वैश्वानरमित्र आजातमग्रिङ्मा कविघ्ं सम्राजमति जनानामात्प्रसन्नं देवः शिकायं षड्वर्माणि ते भ्रमणाशादयामि सोमस्वराजप्रतिनानुस्ताम्मा उर्वर्वर्यो वरुणते गृह्णन्तु जन्त्वानु देवामदन्तो कवचाय होम। ॐ विश्वतक्षुरुतो विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात शम्बाहुभ्यां सम्पतितेर्ध्या वा भूमि जनयन् देवैकनित्यत्रया वौखडमानस्तोगे तनयमानायुमानुगोघमानुस्वीकुरीर्गमानुब्बीरानुद्रवापधिनोरे हविक्मन्त शतमित्वा हवामहे अस्त्राय फटभगतेषां सदा शिवेभ्यो नमो नमः। रुद्राभिषेककर्मणा कृत्वा चलिए प्रारंभ करेंगे अभिषेक जो है। मंगा लो ना तार। हरि ओम। श्रीदेभ्यो नमो नमः। शिवगणेभ्यो नमो नमः। मृत्युञ्जयान्विकण्ठाय शम्भवे अमृतेशाय सर्वाय महादेवेभ्यो नमो नमः। गणानान्त्वा गणपति कुङ्गवामहे प्रियाणान्त्वा प्रियपति कुङ्गवामहे निधिनान्त निधिपति कुङ्गवामहे वशुमां जानिकृतमतमजासि कृतं मा गायत्री तिष्ठुपङ्क्त्याशा बृहत्तुष्णा काकुक्षोचेभिः शम्यन्तत्वा द्विपदाजाश्च तुक्पदा त्रिपदाजाश्च खड्पदाः विछन्दाजाश्च च छन्दाः सूचेभिः संयन्तत्वा सहस्तोमा सहच्छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदश धीरा अन्वालेभिरेरिथ्यो नर्ष्मिन्न जाग्रतो दूरमुदैति दैवं तदुषुप्तश तथैव इति दूरङ्गमं ज्योतिकाञ्ज्योतिरेकं तन्मे मनः शिवशङ्करमस्तु येन कर्माण्यपशो मनीखिनो जग्न्यकृणवन्ति विदथे खुधीरा चक्षुवन्तः प्रजानां तन्मे मनः शिवशङ्करमस्तु चित्प्रज्ञानमुत चेतोधितिज्योतिरन्तरमृतं प्रजासु जस्मन्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवशङ्करमस्तु जेनेदं भूतं भुवनभविक्यत्वमृतेन सर्वं मा जेन संस्थायते श्रुतहोतां तन्मे मनः शिवशङ्करमस्तु शुक जस्मिन् ऋचः सामजोगुं जस्मिन् प्रतिष्ठिता रथानब्बा विवारः जस्मिन् सर्वमोतं प्रजानान् तन्मे मनः शिवशङ्करमस्तु सुखारथीरसस्व मनुख्यान्नीयते भीषुभिर्वाजिनैव प्रतिष्ठं जतजिरञ्जविष्ठं तन्मे मनः शिवशङ्करमस्तु। हरिः ओं। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः शभोविकुं सर्वशपितवादधिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं च भाव्यं मा उतामृतद्विशेषानो यतन्नेनातिरोहते एतावानुषमहिमातो जायाश पुरुषः पादोषवा भूतानि त्रिपादश्यान् प्रेतान् देवे त्रिपादूर्ध उदैत्पुरुषः पादोष्णेहा भवत् पुनः ततो विक्रमं विक्रामशासनानशनेऽभि ततो विराड जायत विराजो अधिपुरुषः स जातो अन्तरिक्ष तपस्यात् भूमिर्पथो पुरः तस्मात् ज्ञासर्वभूतः सम्भृदं बृहदाज्यं मा वसुस्तान् शक्रे वायव्या नारायण्या ग्रामाशये तस्मात् ज्ञासर्वभूतरिचः श्यामानिजग्निरे छन्दागुंषिजग्निरे तस्माद्यदु तस्माद् जायत तस्माद् स्वाजायन्त एके शोभयादतः गावो हजग्निरे तस्मात् तस्मात् जाता अशापयः तं यज्ञं बराहिकिन् प्रोक्षन् पुरुखञ्जातमकृतः तेरदिव् अयजन्त साध्या रिखयशये यत्पुरुखं यददुः कथिधा विकल्पयन्न मुखं किमुशासीत् किं बाहु किमोरुपादौ चैते ब्राह्मणोषमुखमाशत् बाहूराजन्यकृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातक्षोः सूर्यो अजायता शूत्राद्वायुष प्राणश मुखादग्निरजायत नाभ्या आशेतन्तरिक्षगुं शीर्ष्णोर्द्यौः समवर्तत पद्भ्यभूप्रदिशः श्रोत्रात्तथा लोकान् अकल्पयन्नायत्पुरुषेण हविखा देवा यज्ञमतन्वता वसन्तो सासीताज्जङ्ग्रेकम इद्मः श्रद्धभिः सप्ताशासन् परिधयस्त्रिः सप्तसमिदः कृताः देवा यज्ञन्तन्वाना अबधन् पुरुखं पशुं मा जिग्नेन जिग्नमयजन्त देवास्तानि धर्पाणि प्रथमाज्यासन्नातेहनाकङ्गहिमानः च चन्द्र यत्र पूर्वेशाद्याः सन्ति देवः अद्भ्यः सम्भृतः पृथिव्यैरसा विश्वकर्पणः समवर्तत्याग्रे तस्य तष्टाभिततध्रूपमेते तन्मर्तस्य देवत्वमाजानपग्रे वेदाहमेतं पुरुषं महान्त्यमादित्यवरणं तमसः परस्तातो त्वमेव विदित्वाति मृत्युमेति नान्यः पन्था विदते अनाया प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधापि जायते तशयोनिं परिपश्यन्ति धीरा स्तस्मिन्नासस्तुर्गुणानि विषवा यो देवेभ्यो आदपतेर्यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्रह्मणे रुचं ब्रह्मं जनयन्तो देवा अग्रे तद्भ्रुवन्नाय स्वैवं ब्राह्मणो विद्यत स देवा अशनवसे श्रेष्ठते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वेन चत्राणि रूपमश्विन व्याप्तं मा शिषण्डिखाण मुम्ब इखाण सर्वलोकं मा इखाण हरिः ॐ मा आशुः शशानो बृखभो न भीमो घनाघनः शोभणश्च शरेखणीनां मा सङ्क्रन्दनो निमिक एकवीरः शतगुंशेन अजयसाकमिन्द्रः सङ्क्रन्दनेन निमिखेण जुषुणाजुत्कारेण दुष्टवनेन धृष्णुना तदिन्द्रेण जयत सहध्वजुधो नारिको हस्तेन विष्णाः स इकोहस्तैः शनिकङ्गभिर्वशेषगुंशयुध इन्द्रो गणेन सगुंश्रोमपाबाहु शर्दुत्यधन्वा पदिभिरस्ताभिरस्ता बृहस्पतिः परिदेयारथेन रक्षोहा मित्रा अपबाधमाना प्रभञ्जन्सेन प्रमिणो जुधा जयन्नमेकवितारथानां बलविन्यायस्थवीरः प्रवीरः सहस्वान् वाजे सहमान उग्रः अभिवीरो अभिसत्वा सहोजा चैत्रमिन्द्रतमातिष्ठ गोवित। गोत्रभिदङ्गोऽपि त्वं बाहुञ्जयन्तममृणं प्रणममोजसा इमगुंसजाता अनुवीर्यदधमिन्द्रगुंसखायो अनुषगुंरभतध्वं अभिगोत्राणि सहसा मारुदयो वीरः शतमन्युरिन्द्रः दुश्चवनः पृखणास्माकगुंसेन अवतुत्प्रयसो इंद्र आसानेता बृहस्पति दक्षिणः जिग्नपुर एतु सोमा देवसेनानाभजञ्जतीनां जयन्तीनां मरुतो जन्तवग्रह्मा इन्द्रश विष्णो वरुणश राज्ञ आदित्यानां मरुता गुंसदेवग्रह्मा महामानस भुवना चवानां गोखो देवानां जयतामुदस्तात् उद्धरिखयघवञ्जुधाननां मामकामनां गुंसे उद्धृतहन् वाजिनान् जयन्तां जन्तु घोखाः अस्माकमिन्द्र समिते कुद्वेखवा इखवा जयन्तु अस्माकं वीरे उत्तरे भवन्तु स्मा उदेवा विखाहवेकु अभिकाञ्चितं प्रबलोभियन्ति गृहाणां गान्यप्यपरेहि अभिप्रेहे निर्दहिर्सु सौकैरन्ध्रै मित्रान्तमसा सचन्तां अवशिष्टा परापता सर्वे ब्रह्मशगुंसिते गच्छात्रतान् प्रपद्यस्वमा कञ्चनोचिकः प्रेता जयता नरः इन्द्रो वः शर्मचुतु उग्राः सन्तु बाहवो धृथा जथा सथा असौ जौषेना मरुखा परेखामभैति न ओजसा स्पर्धमाना ताङ्गुहत तमसा वृतेन जथामि अन्यो अन्यन्न जानना जत्र बाणाः शम्बदन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पति शर्म चक्षतु विश्वाहा शर्म चक्षतु वर्माणि ते वर्मणा साधयामि सोमस्वराजवृतेनानुवस्तां पुरर्वरेयो वरुणते कृणोतु जन्तन्त्वानुदेव्वा वदन्तो हरिः ॐ बिभ्राण बृहत् पिबतु सौम्यं मद्वायुर्ददज्ञपतपविहृतं मा वातजूतो जो अभिरक्षति मना प्रजाः पुपोख पुरुधा विराजति उदित्यञ्जातवेदसन्देवं वहन्ति केतवः दिशे विश्वाय सूर्यं माजेना पावकचक्षसा भुरण्यन्तं जनान् अनूतं वरुण पश्यसि दिव्यावतृगु आगातगुं रथेन सूर्यत्वचा मध्वाजगुंशमञ्जाते तं प्रत्नथा यवंश्चित्रं देवानां मातं प्रत्वथा पूर्वथा विश्वथे मथा ज्येष्ठतातिम्बरहि खदगुं सर्वेदं प्रतिचीनं वृजनन्दोहशे धुनीमा जयन्तु मनुया सुवर्धसे अयं वेन सूर्यप्रश्निग्रभज्योतिर्जरायुर्जसोऽभिमाने इमं पागुं सङ्गमे सूर्यशशिसुन्न विभ्रामतिभिरिहन्ते चित्रं देवानामुदगादं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षगों सूर्य आत्मा जगतस्तु च आन इडाभिर्वसुसे सुस्ति स्वानरः सविता देव एतो अपि जथा जुवानो मत्स्थानो विश्वं जगदभित्वे मानिका जद्यते कज्वृदहन् सूर्यः सर्वं तदिन्द्रसेवसे तरणी विश्वदर्शदो घृतशि सूर्य विश्वमाभासि रोचनं मात सूर्यस्य देवत्वं महित्व्यामत्यार्कर्ततवगुं संजभारायज्ञयुग्धहरितः सदस्तादाद्रातीव सस्तनुस्तमस्मिन् तन्नमित्रस्य वरुणभे सूर्यरूपं कृणुते द्यूरूपस्थे अनन्यमन्यध्रुवदशपाजः कृष्णमन्यधरितः शम्भरन्ति बणमहाम् असि सूर्यबणादित्यमः असि महस्ते सतो महिमा फनस्य देतावमः असि बट्सूर्यस्रावमः असि सत्रादेवमः असि मह्ना देवानां सूर्यः पिरोहितो बिभृजुत्रिताम्ब्यं श्रायन्त इव सूर्या विश्वे दिवक्षता वशूनि जाने जनमान ओजसा प्रतिभागनधिधितं अद्या देवा उदिता सूर्यनिरगुंहसः प्रिभृता निरवद्यात् तन्नमित्रो वरुणो मामहन्तादितिः सिन्धु पृथिवी उदद्यौः आकृष्णेन रजसा वृतमानो निवेशयन् मृतं मर्त्यञ्च हिरण्ययेन सवितारथेन देवो जातिभुवनानि पश्यन् ॐ भू ॐ भुव ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत्ते नमः जाते रुद्रशिवा तनूरघोरपापकासिनीते अनससन्तमया गिरिचन्ताभिचाकशीः जामि कुङ्गिरिसन्तहस्ते बिभृखसभे शिवां कृतमां कुरु माहि गुंशैः पुरुखं जगत शिवेन वचताग्रे साक्षापतामशी जथा न सर्मेजतगुंशुमना असत अथिवोचादधिभक्ता प्रथमो देव्योऽभिगक अहिंस सर्वांस धान्यो धराची पराशुवाः असौ जस्ताम्रो अरुणा उत्तरप्रभुः सुमङ्गला जेषैनकुं रुद्रा अभितो दिक्षुषिता सहस्रशोवैखागुं हेड एमहे असौ जोपसर्पति नीलग्रीभ्यो विलोहिता उतैनं गोपा अदृशन् दिशन् नुदजार्दः सृष्टो मृतयातिनामस्तु नीलग्रीभाय सहस्राक्षाय मेडुके अथो जे असत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्यमुभरोरार्त्योर्जाम्मा जासते हस्त इखता पराभो भगवो बपः विचन्दनुः कपर्दिनो विशल्यो बाणवा उत अनेषण्यसजा आभूषणिखङ्गदे जातिर्हेतिर्मृढुमस्ते बभूवते धनुः तस्मस्मयान् विश्वत्वमक्ष्मया परिभुजः परियते धन्वोर्हेतिर्स्मान् वृणुत विश्वता अथोजसा। ईखोधिरस्तावार्यस्मान्निदेहितं अवतत्वा धनुषगुं सहस्रसदेषु दे निशल्यमान सुमना भवः नमस्त आयुधाय नातताय उभाभ्यामुदते नमो बाहुभ्यां तव धनवने मानो महन्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितन्मानो वदेहि पितरमोतरस्मान प्रियस्मानुरुद्रिखः मानस्तोके तनये मानायुखिमानो गोखुमानो अश्वे खुरीरिखः मानव्येरानुद्रभावधीनो रे हविगमन्तः शतमित्वा हवामहे इन्द्रो विदस्त्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो वरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातो पयः पृथिव्यां पय ओषधि गोपयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रतिसन्तु मह्यं मा विष्णोरराटमशिर्विष्णो स्वप्ने स्तोर्विष्णो सूरशिर्विष्णो ध्रुवो श्री वैष्णवत्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्र वरुणो देवता ओम सदाय नमः कल सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि। ॐ सर्वेकां वा एकत्वेदानां गुङ्रसो यस्तां सर्वैकामैवेन वेत वेदानां गुङ्रसो विषञ्चते। शान्ते शान्ति सदान्तिर्भवतु सर्वारिष्ट सुशान्तिर्भवतु। यदक्षरं प्रभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद। परमेश्वराय नन्देश्वराय शां सदाशिवेभ्यो नमो नमः। अनेन कृतेन अर्चनेन रुद्राभिषेककर्मणा कृत्वा श्री भवानी शंकर प्रियता नमः श्री शां सदाशिवार्पणमस्तु। शुद्धोदकेन स्नानं शुद्धवारः सर्वशुद्धवालो मणिवालस्ते अश्विनः श्वेताः श्वेताक्षोरुळर्षे रुद्राय पशुपतये कारणाश्यामा अवलिप्तात् रौद्रानभो रूपा पार्जन्याः शिशां सदाशिवेभ्यो नमो नमः। शुद्धोदकेन स्नानीयं जलं समर्पयामि। शुद्धोदकेन स्नानयान्तेः श्री शां सदाशिवेभ्यो नमो नमः। शुद्धोदकेन स्नानीयं जलं समर्पयामि। उपरान्तेन वस्त्रेण समर्पणम्। चलिए वस्त्र पुनः अर्पण करेंगे, वस्त्र जिन्हें अर्पण करेंगे। ॐ असौजो वसर्पति नीलग्रीभो विलोहितः उतैनं गोपा अदृशन् अदृशन्। सजिष्ठो मृतयार्थिनः उदेशां सदाशिवेभ्यो नमो नमः। वस्तुवस्त्रेण समर्पयामि। युवा श्वासा प्रभीतगात् उष्णेण भवति जायमानः तं दिरासकवया उन्यन्ति स्वध्वो मनसाय देव्ययन्तः। हरि ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा ऊर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् तां गन्धर्वा अखनौस्त्वामिन्द्रस्वां बृहस्पतिः त्वामुखदेशो वो राजा विद्वान् विक्ष्माद्यमुच्यत अहिरिव भोगैः प्रजेतिं बाहुञ्जाया हेतिक्परिबाधमानः हस्तग्नो विद्वद्वायुधानिशं परिपातु विश्वतः शिशां सदाशिवेभ्यो नमो नमः। चन्दनानुलेपनं भस्मानुलेपनं समर्पयामि। सुगन्धितैल्यं समर्पयामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् गन्धद्वारां दुरादर्शा नित्यपुष्टां करिषणेम् ईश्वरे सर्वभूतानां तामिहोपहवे श्रेयं। शिशां सदाशिवेभ्यो नमो नमः। पुष्पानुलेपनं तिलकानुलेपनं समर्पयामि। सुगन्धितैल्यं समर्पयामि। सुगन्धितैल्यान्तेः श्वेतक्षतं समर्पयामि। अक्षन्नमीमदन्तः वप्रियाय धूखत सुग्नो न विष्ठयामते ह्यो सान्विन्द्रते हरिः। शिशां सदाशिवेभ्यो नमो नमः। अक्षतान् समर्पयामि। अथ पुष्पं समर्पयामि। बिलपत्राणि समर्पयामि। नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिआयुधं त्रिहजनमपावसंहारं बिलपत्रां शिवार्पणं बिलपत्राणि समर्पयामि। बिलपत्राण्यन्तेः पुष्पं समर्पयामि। पुष्पमाल्यां समर्पयामि। ऊखदिः प्रतिमोद्दध्वं पुक्पवति प्रभुवरि अस्वाजित् इव सरिद्वरिः वीरुदः पार्जिष्णवः माल्यादीनि सुगन्धीनि माल्यत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थां प्रतिगृह्यतां। बिलपत्राणि समर्पयामि। पुष्पं समर्पयामि। अथ दुर्वाकुराणां समर्पयामि। काण्डात् काण्डात् परोर्हन्ति परुखः परुखस्परि एवानो दूर्वे प्रतनुषः श्रेण सतेन च। दुर्वाकुराणां समर्पयामि। नानापरिमद्रव्याणि समर्पयामि। शिशां सदाशिवेभ्यो नमो नमः। ॐ चन्द्रमा मनसो जातृक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादिग्निरजायत धूरसे धूर्वधुर्वन्दन् धूर्वतञ्जोष्मान् धूर्वति तन्धूर्वं वं धूर्वा महादेवानामनितमिमगुंसनितमं पवित्रमं जुष्टतमं। देव्यहूतमं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारवृन्दे भवं भवानी सहितं नमामि मन्दारमालागुलितालकाये कपालमालाङ्कृतशेखराये दिव्यांबराय च दिगंबराय नमः शिवाय च नमः शिवाय। श्रीनन्देश्वराय शां सदाशिवेभ्यो नमो नमः। धूपं दीपं दर्शयामि आघ्रापयामि समर्पयामि जलयाचमन्यं समर्पयामि जलयाचमनयान्ते हस्तौ प्रक्षालनं समर्पयामि। हस्तौ प्रक्षालयान्ते नैवेद्यां निवेदितम्। ॐ नाभ्या आसीदन्तरिक्षगुं शेष्णोर्द्यौः समवर्तत पदव्या बहुवृदिशः श्रोत्रात् तथा लोकान् अकल्पयन्। यद्बुरुखेण हविका देवायक्रमतपदवसन्तोषासीदाजङ्ग्रेकमहासारथ्यभिः नैवेद्यं निवेदयामि। ताम्बूलं समर्पयामि। जले आचमन्यं प्राणाय स्वाहा, पानाय स्वाहा, दानाय स्वाहा, समानाय स्वाहा, घ्राणाय स्वाहा। मध्ये पाणिरुत्तरभूषणं समर्पयामि। आचमन्यं जलं समर्पयामि। मुखे आचमन्यं जलं समर्पयामि। भगवतीशां सदाशिवेभ्यो नमो नमः। नैवेद्यां निवेदयामि। नैवेद्यान्ते नमस्कृत्वां प्रार्थना नमस्कृत्वां हरि ओम। वंदे देवउमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नकभूषणं मृगधरं वंदे पशूनां पतें वंदे शूरिसाङ्कवह्निनयनं वंदे मुकुन्दप्रियां वंदे भक्ताञ्जनं श्रेयं च वरदां वंदे शिवां शङ्करं। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा प्रार्थात् विहितं विहितं वा सर्वमेतं क्षमस्व। जय जय करुणाब्धे शिव महादेव शंभो। आत्मा तुम गिरिजामती सहचरा प्राणां शरीरं गृह पूजान्ते विषयोपभोगरचना निद्रा समाधिस्थिते संचारा प्रदयो प्रदक्षिणविधे स्तोत्राणि सर्वाङ्गिरौ यद्यत् कर्म करोमि तद्रदखिलं शंभो तव आराधनं। श्रीनर्मदेश्वराय शां सदाशिवेभ्यो नमो नमः। अपराधसहस्राणि क्रियन्ते हरिशं मया दासोऽयमिति मामत्वां क्षम्यतां परमेश्वराः। क्षमा प्रार्थना समर्पयामि। होल शिवशंकर भगवान की जय। शिव नमः पार्वती पतये हर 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 महादेव शंभो। जल लेकर के समर्पण करेंगे कर्म। अनेन कृतेन अर्चनेन भगवते शां सदाशिवेभ्यो रुद्राभिषेककर्मणा कृत्वा श्री भवानी शंकर रुद्रदेवता प्रियता नमः। यदक्षरं पदभ्रष्टं मात्राहीनं च भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः। श्री शां सदाशिवेभ्यो नमो नमः। आरती ले लेंगे। प्रणाम कर। I could.